ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द इति श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः 12 मैत्रेय उवाच इति ते वर्णितः क्षत्तः कालाख्यः परमात्मनः महिमा वेदगर्भोत यथा स्राक्षीन् बोध मे ससर्जाग्रे अन्धतामिश्रम् अततामिश्रमादिकृते महामोहं च मोहं च तमश्चाज्ञानवृत्तयः दृष्ट्वा पापीयसीं सृष्टिं नात्मानं बह्वमन्यत भगवद्ध्यानपूतेन मनसान्यां ततो सृजते सनकं च सनन्दं च सनातनमथात्मभूः सनत्कुमारं च मुनीन् निष्क्रियान् ऊर्ध्वरेतसः तान् बभाषे स्वभुः पुत्रान् प्रजासृजत पुत्रकाः तन्नैच्छन्मोक्षधर्माणो वासुदेवपरायणाः सोऽवध्यातः सुतैर्येवं प्रत्याख्यातानुशासनैः क्रोधं दुर्विषहं जातं नियन्तुम् उपचक्रमे धिया निगृह्यमानोऽपि भ्रुवोर्मध्यात् प्रजापतेः सद्यो जायत तन्मन्युः कुमारो नीललोहितः स वै रुरोध देवानां पूर्वजो भगवान् भवः नामानि कुरु मेधातः स्थानानि च जगद्गुरो इति तस्य वचः पाद्मो भगवान् परिपालयन् अभ्यधाद् भद्रया वाचा मारोधिस्तत्करोमि ते यधरोधि सुरश्रेष्ठ तोद्वेग इव बालकः ततस्त्वामभिधास्यन्ति नाम्ना रुद्र इति प्रजाः हृदिन्द्रियाण्यसुर्व्योम वायुरग्निर्जलं महि सूर्यश्चन्द्रस्तपश्चैव स्थानान्यग्रे कृतानि मे मन्युर्मनुर्महिनसो महान् शिवरुतध्वजः उग्ररेता भवः कालो वामदेवो धृतव्रतः धीर्वृत्तिरुषणो मा च नियुत्सर्भिर्यिलाम्बिका इरावती सुधा दीक्षा रुद्राण्यो रुद्रते स्त्रियः गृहाणैतानि नामानि स्थानानि च सयोषणः येभिः सृज प्रजा बह्वीः प्रजानामसि यत्पतिः इत्यादिष्टः स गुरुणा भगवान् नीललोहितः तत्त्वाकृति स्वभावेन ससर्जात्मसमाः प्रजाः रुद्राणां रुद्रसृष्टानां समन्ताद् ग्रसतां जगते निशाम्यासङ्ख्यशो यूतान् प्रजापतिरशङ्कत अलं प्रजाभिः सृष्टाभिः ईदृशीभिर्सुरोत्तम मया सह दहन्तीभिः दिशश्चक्षुर्भिरुल्बणैः तप आतिष्ठ भद्रं ते सर्वभूतसुखावहं तपसैव यथा पूर्वं सृष्टा विश्वम् इदं भवान् तपसैव परं ज्योतिः भगवन्तम् आदोक्षजं सर्वभूतगुहावासम् अंजसा विन्दते पुमान् मैत्रेय उवाच एवम् आत्मभुवादिष्टः परिक्रम्य गिरां पतिं बाडमित्यमुमामन्त्र्य विवेश तपसेवनम् अथाभिध्यायत सर्गं दशपुत्राः प्रजज्ञिरे बहवचतियुक्तस्य लोकसन्तानहेतवः मरीचिरात्र्यङ्गिरसौ पुलस्त्यः पुलः क्रतुः भृगुर्वसिष्ठो दक्षश्च दशमस्तत्र नारदः उत्सङ्गान्नारदो जज्ञे दक्षो अङ्गुष्ठात् स्वयम्भुवः प्राणाद्वसिष्ठः सञ्जातो भृगुस्त्वचीकरात् क्रतुः पुलहो नाभितो जज्ञे पुलस्यः कर्णयोर्ऋषिः अङ्गिरामुखतो अक्ष्णो अत्रिर्मरीचिर्मनसो भवते
धर्मः स्तनाद् दक्षिणतो यत्र नारायण स्वयम् अधर्मः पृष्ठतो यस्मात् मृत्युर्लोकभयङ्करः हृदि कामो भ्रुवः क्रोधो लोभश्चादरदच्छदात् आस्यादुवाक्सिन्धवो मेढ्रात् निवृत्तिः पायो रागाश्रयः छायायाः कर्दमो जज्ञे देवहूत्याः पतिप्रभुः मनसो देहतश्चेदं जज्ञे विश्वकृतो जगत् वाचं दुहितरं तन्वीं वयम्भूर्हरति मनः अकामां चकमेक्षतः सकाम इति न श्रुतम् तम् अधर्मे कृतमतिं विलोक्य पितरं सुताः मरीचिमुख्या मुनयो विश्रम्भात् प्रत्यबोधयन् नैतत् पूर्वैः कृतं त्वध्ये न करिष्यन्ति चापरे यत्त्वं दुहितरं गच्छेर् अनिगृह्याङ्गजं प्रभुः तेजीयसामपि एतत् न सुश्लोक्यं जगद्गुरो यद्वृत्तम् अनुतिष्ठन् वै लोकः क्षेमाय कल्पते तस्मै नमो भगवते य इदं स्वेन रोचिषा आत्मसंव्यञ्जयाम् आस स धर्मं पातुमर्हति स इत्थं गृणतः पुत्रान् पुरो दृष्ट्वा प्रजापतिं प्रजापतिपतिस्तन्वं तत्याज व्रीडितस्तथा तां दिशो जगृहुर्घोरां निहारं यद्विदुस्तमः कदाचिध्यायत स्रष्टुः वेदा आसंश्चतुर्मुखात् कथं स्रक्ष्याम्यहं लोकान् समवेतान् यथा पुरा चातुर्होत्रं कर्मतन्त्रम् उपवेदनयैः सह धर्मस्य पादाश्चत्वारः तथैवाश्रमवृत्तयः विदुर उवाच स वै विश्वसृजाम्यीशो वेदाधीन्मुखतो सृजत् यद्यद्येनासृजद्देवः तन्मे ब्रूहि तपोधन मैत्रेय उवाच ऋग्यजुस्सामथर्वाख्यान् वेदान् पूर्वादिभिर्मुखैः शास्त्रं युज्यां स्तुतिस्तोमं प्रायश्चित्यं यदाक्रमात् आयुर्वेदं धनुर्वेदं गान्धर्वं वेदमात्मनः तापत्यं चासृजद्वेदं क्रमात् पूर्वादिभिर्मुखैः इतिहासपुराणानि पञ्चमं वेदम् ईश्वरः सर्वेभ्य एव वक्त्रेभ्यः ससृजे सर्वदर्शनः षोडशयुक्तौ पूर्ववक्त्रात् पुरेष्यग्निष्टु तावत् आप्तोर्यामातिरात्रौ च वाजपेयं सघोत्सवम् विद्यादानं तपःसत्यं धर्मस्येति पदानि च आश्रमांश यथा संख्यम् असृजत् सह वृत्तिभिः सावित्रं प्राजापत्यं च भ्रामं चात्तबृहत्तथा वार्ता सञ्चयशालेन शिलोञ्च इति वै गृहे वैकानसा वालकिल्य औदुम्बराः पेन पावने न्यासे कुटीचकः पूर्वं बह्वोधो हंसनिष्क्रियो आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्तथैव च एवं व्याहृतयश्चासन् प्रणवो ह्यस्य दह्रतः तस्योष्णिकास्तीत् लोमभ्यो गायत्री च त्वचो विभोः त्रिष्टुं मांसात् स्नुतो अनुष्टुभ जहत् यस्नः प्रजापतेः मज्जायाः पङ्क्तिरुत्पन्ना बृहति प्राणतो भवत् स्पर्शस्तस्या भवज्जीवः वरो देह उदाहृतः उष्मानम् इन्द्रियाण्याहुः अन्तस्था फलमात्मनः वरा सप्तविहारेण भवन्ति स्म प्रजापतेः शब्दब्रह्मात्मनस्तस्य व्यक्ता अव्यक्ता आत्मनः परः
ब्रह्मावभाति विततो नानाशक्त्युपबृंहितः ततो अपराम् उपादाय ससर्गाय मनोदधे ऋषीणां भूरिवीर्याणाम् अपि सर्गम् अविस्तृतम् ज्ञात्वा तद्रुतये भूयः चिन्तयामास कौरव अहो अद्भुतं एतन्मे व्यापृतस्यापि निध्यता न ह्येधन्ते प्रजा नूनं दैवमत्र विघातकम् एवं युक्तकृतस्तस्य दैवं चावेक्षतस्तथा तस्य रूपमभूद् द्वेधा यत्कायमभिचक्षते ताभ्यां रूपविभागाभ्यां मिथुनं समपद्यत यस्तु तत्र पुमांसोऽभूत् मनुस्वयंभुवस्वराट् स्त्रियासीत् शतरूपाख्या महेश्यस्य महात्मनः तथा मिथुनधर्मेण प्रजा येदाम्बभूविरे स चापि शतरूपायां पञ्चापत्न्यान्याजीजनत् प्रियव्रतो उत्तानपादो तिस्रः कन्याश्च भारत आकूतिर्देवहूतिश्च प्रसूतिरिति सत्तमम् आकूतिं रुचये प्रादात् कर्धमायतु मध्यमां दक्षायातात् प्रसूतिं च यत आपूरितं जगत् इति श्रीमद्भागवत महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 12 सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।